श्रीः श्रीमते रामानुजाय नमः श्रीमते निगमान्तमहादेशिकाय नमः श्रीरङ्गरामानुजमहादेशिकाय नमः श्रीरामकर्णामृतं श्रीराम जय राम जय जय राम श्रीरां जय राम जय जय राम श्रीराम जय राम जय जय राम ट्वेण्टिफिफ्थ् श्लोक वृक्षे वृक्षे संगाः संगे सङ्गे सङ्गे मञ्जुलामोदवाक्यं वाक्ये वाक्ये मञ्जुलाभगोष्ठी गोष्ठ्यां गोष्ट्याम त्वत्कदा रामचन्द्र दुरिततिमिरचन्द्रो दुष्टकचन्द्रघा सुरकुवलय चन्द्रसूर्य पुंसा चन्द्रगा स्वजननिवह चन्द्र शत्रुराजीवचन्द्रगा प्रणतकुमुद चन्द्र पादुमां रामचन्द्रः कल्याण तं कौसिगयज्ञबालम् कलानिधिं काञ्जनशैलतीरं कञ्चादनेत्रं करुणासमुद्रं कागुस्तरामं कलयामि सिद्धे राजीवायदलोचनं रघुवरं नीलोत्बलस्यामलं मन्दाराञ्जितमण्डपे सुललिते सौवर्णके पुष्पके आस्ताने वरत्र राजिगचिते सिंहासने संस्थितम् सीतालक्ष्मण लोकबालसहितं वन्दे मुनीन्द्रास्पतम् ध्याये रामम् सुदां सुं नदसकलभवारण्यदाभप्रकारं श्यामं शान्तं सुरेन्द्रं सुरमुनिविनुतं कोडिसूर्यप्रकाशं सीता सौमित्रिसेव्यं सुरनरसुगमम् दिव्यसिंहासनस्तं सायाग्ने रामचन्द्रं स्मितरुचिरमुगं सर्वदा मे इन्द्रनीलमणिसन्निबदेहं इन्द्रनीलमणिसन्निबदेघं वन्दनीयमसकृन्मुनिवृन्दैः लम्बमानतुलसीवनमालं चिन्तयामि सददं रघुवीरम् सम्पूर्णचन्द्रवदनं सरसीरुगाक्षं। माणिक्यकुण्डलधरं मुकुडाभिरामं साम्बेयगौरवसनम् सरचाभहस्तं श्रीरामचन्द्रमणिसं मनसा स्मरामि माधुपास्वे चरन्तं मणिमयशयने मञ्जुभूषाञ्जिदाङ्गं मन्दं मन्दं पिबन्दं मुगुलिदनयनम् स्तन्यमन्यस्तनाक्रम् अङ्गुल्याक्रै स्पृशन्तं सुगभरवसया सस्मितालिङ्गिताङ्गं काडं काडं जनन्या हृदयं मामगं रामबालम् रामापि रामं नयनाभिरामम् वाचापि रामं, वाचा रामं बदनाभिरामं सर्वाभिरामं स सदा विरामं वन्दे सदा दाशरथिं च रामम् राशब्दोचारमात्रेण मुगा निर्यादिपादकाः पुनःप्रवेशभीत्या च मगारस्तु कवाडवत् अनर्गमाणिक्य विराजमान सोबनाभ्याम् शेषबृन्दारकबन्दि नमो नमो रामपदां भुजाप्याम् सर्वं श्रीकृष्णार्पणमस्तु अडियेन् रामानुजदासन् लोका समस्त सुखिनो भवन्तु सर्वे जना सुखिनो भवन्तु